देवी नारायणीयं दशकं 36। त्वमेव मूलप्रकृतिस्त्वमात्मा त्वमस्य रूप बहुरूपिणी च दुर्गा च राधा कमला च सावित्री आख्या सरस्वत्यपि च त्वमेव दुर्गा जगद्दुर्गतिनाशिनी त्वं श्रीकृष्णलीला रसिकासि राधा शोभास्वरूपासि गृहादिषु श्रीः विद्यास्वरूपासि सरस्वतीं च सरस्वतीः गुरुशापनष्टां त्वं याज्ञवल्क्याय ददात विद्यां त्वामेव वाणी कवचं जपन्तः प्रसाद्य विद्यां बहवो जग्मुः त्वं देवी सावित्र्यभिधां ददासि प्रसादतस्ते खलु वेदमातुः लेभे नृपाणो श्वपतिस्तनूजा नाम्ना च सावित्र्य भवत् किलैष सा सत्यवन्तं मृतमात्मकान्तम् आजीवयन्ती श्वशुरं विधाय दूरीकृतान्त्यं दनयानसूत यमाद्गुरोराप च धर्मशास्त्रं स्कन्दस्य पत्नी खलु बालकादिष्टात्री च षष्ठीति जगत्प्रसिद्ध त्वं देवसेनादनदादनानाम् अपुत्रिणां पुत्रसुखं ददासि सत्कर्मलब्धे तनये मृते तु प्रियव्रतो दूयत भक्तवर्यः तं जीवयित्वा मृतमस्य दत्त्या स्वभक्तवात्सल्यमदर्शयस्त्वं त्वमेव गङ्गा तुलसीधरा च स्वाहा स्वधा त्वं सुरभिश्च देवी त्वं दक्षिणा कृष्णमयी च राधा ददासि राधामय कृष्णतां च त्वं ग्रामदेवी नगराधिदेवी वनाधिदेवी गृहदेवता च सम्पूज्यते भक्तजनैश्च याया सा त्वमेवासि महानुभावे यद्यत् श्रुतं दृष्टमपि स्मृतं च तत्तत्त्वदीयं हि कला विषजालं न किञ्चनास्त्येव शिवे त्वदन्यदे भूयोऽपि मूलप्रकृते नमस्ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते जय आदिपराशक्ति की जय।